उमासहस्रं सप्तत्रिंशस्तबकं 37th chapter. उद्दीपयतु न शक्तिम् आदिशक्तेर्दरस्मितं तत्त्वं यस्य महासूक्ष्मम् आनन्दो वेति संशयः पूर्णं प्रज्ञातृसद्ब्रह्म तस्य ज्ञानं महेश्वरी महिमा तेज आहोस्वित् शक्तिर्वा प्राण एव वा प्रचक्षते चिदात्मत्वं ज्ञातुर्ज्ञानस्य चोभयोः प्रदीपस्य प्रभायाश्च ज्योतिराकृतितां यथा चित एकपदादत्वात् चिच्चिता न विशिष्यते तस्मात् गुणत्वं ज्ञानस्य शङ्करेण निराकृतं ज्ञातुर्ज्ञानं स्वरूपं स्यात् न गुणो नापि च क्रिया यदि स्वस्य स्वरूपेण वैशिष्ट्यमनवस्थितिः वाचैव शक्यते कर्तुं विभागः स्वस्वरूपयोः नानुभूत्या ततो द्वैतं सच्चक्त्योर्व्यावहारिकं ब्रह्मज्ञानस्य पूर्णस्य विषयो द्वौरुदीर्यते सा ब्रह्मणो व्यापकत्वा वस्तुतो नातिरिच्यते विकासादपि संकोचात् स्वर्गप्रलययोर्द्वयोः प्रज्ञानस्य बुधैरुक्तौ जन्मनाशा उभौ दिवः धर्मभूतं परस्येदं न कार्यं परमं नभः अखण्डत्वान्न विकृतिः विश्वस्मिन् प्रकृतित्वतः आकाशे परमे दीप्यते प्रज्ञानं परमात्मनः एकाग्रत्वात् प्रवृद्धोष्मा गभीरम् अभवन्मः त्रिदैव धर्मभूतस्य ज्ञानस्य विकृतिं विना शुद्धत्वविषयत्वाभ्यां महास्त्वाच्च दशात्रयं विज्ञाने भाति ये भान्ति भावाद्रव्यगुणादयः न किञ्चिदनुभूयन्ते विज्ञानो परमेतु ते एवं स्वतः प्रकाशत्वं विषयाणां न दृश्यते सिद्धिश्च परतो न स्यात् सम्बन्धं कञ्चिदन्तरा दृश्यते विषयाकार ग्रहणे स्मरणे च धीः प्रज्ञाविषयतादात्म्यम् एवं साक्षात् प्रदृश्यते न चित् समष्टिविज्ञान विभूति अखिलं जगत् विषयव्यष्टिविज्ञान तादात्म्यं नोपपद्यते यथा अस्मदादिविज्ञाने ध्येयं बुद्धिरिति द्वयं पूर्णे समष्टिविज्ञाने विकृतिप्रकृतिस्तदा परिणामो यदा स्वप्नः सूक्ष्मस्य स्थूलरूपतः जाग्रत्प्रपञ्च एषः स्यात् तदेश्वरमहाचितः विकृति सर्वभूतानि प्रकृति परदेवता सतपादस्तयोराध्या त्रिपादी गीयते परा कबलीकृत्य संकल्पाने कापि स्याद्यदा मतिः भूतानि कबलीकृत्य देवतापि तथा परा भूतानामात्मसर्गे संवृतौ च तदा आत्मनि प्रभवेद्देवता श्रेष्ठा संकल्पानां यदा मतिः अनुभूत्यात्मिका सेयम् ईशशक्ति परात्परा आधारचक्रे पिण्डेषु विराजति विभिन्नवत् सूक्ष्मस्थूले ततः शाखे विद्युच्छक्तिसमीरवत् तत्राध्यज्ञानशक्तिः स्यात् क्रियाशक्तिरनन्तरा ज्ञानेन्द्रियाणि प्रथमा विभूतिर्मनसा सह कर्मेन्द्रियाणि त्वपरा विभूतिः सहसा सह क्रियामूलमुतज्ञानमूलं किमिति चिन्तयन् आत्मशक्तिमितो विद्वान् अमृतत्वाय कल्पते गभीरा सुतरामेताः कालिका तत्त्वकारिकाः धियो भासो गणपतेः भवन्तु विदुषां मुदे श्री उमये नमः श्री उमये नमः श्री उमये नमः।